अथ 57 सर्गः। कथयित्वा तु दुःखार्तः सुमन्त्रेण चिरम् सः रामे दक्षिणकूलस्थे जगामस्वगृहम् गुहः। भरद्वाजाभिगमनम् प्रयागे च सभाजनम् आगिरेर्गमनम् तेषाम् तत्र स्थैरभिलक्षितम्। अनुज्ञातः सुमन्त्रोऽथ योजयित्वा हयोत्तमान् अयोध्यामेव नगरीम् प्रययौ गाढदुर्मनाः। सवनानि सुगन्धीनि सरितश्च सरांसि च पश्यन् यत्तो ययौ शीघ्रम् ग्रामाणि नगराणि च। ततः सायाह्नसमये द्वितीये हनिसारथिः अयोध्याम् समनुप्राप्य निरानन्दाम् ददर्शः। सशून्यामिव निःशब्दाम् दृष्ट्वा परमदुर्मनाः सुमन्त्रश्चिन्तयामास शोकवेगसमाहतः। कच्चिन्न स गजासाश्वासजना सजनाधिपा रामसन्तापदुःखेन दग्धा शोकाग्निना पुरी इति चिन्तापरः सूतो वाजिभिः शीघ्रयायिभिः नगरद्वारमासाद्य त्वरितः प्रविवेशः। सुमन्त्रमभिधावन्तः शतशोथसहस्रशः क्व राम इति पृच्छन्तः सूतमभ्यद्रवन्नराः। तेषाम् शशंस गङ्गायामहमापृच्छ्य राघवम् अनुज्ञातो निवृत्तोऽस्मि धार्मिकेण महात्मना। ते तीर्णा इति विज्ञाय बाष्पपूर्णमुखा नराः अहोधिगिति निःश्वस्य हारामेति विचुक्रुषुः। शुश्राव च वचस्तेषाम् वृन्दम् वृन्दम् च तिष्ठताम् हता स्म खलु येनेह पश्याम इति राघवम्। दानयज्ञविवाहेषु समाजेषु महत्सु च न द्रक्ष्यामः पुनर्जातु धार्मिकम् राममन्तरा। किम् समर्थम् जनस्यास्य किम् प्रियम् किम् सुखावहम् इति रामेण नगरम् पित्रेव परिपालितम्। वातायनगतानाम् च स्त्रीणामन्वन्तरापणम् राममेवाभितप्तानाम् शुश्राव परिदेवनाम्। स राजमार्गमध्येन सुमन्त्रः पिहिताननः यत्र राजा दशरथस्तदेवोपययौ गृहम्। सोऽवतीर्य रथाच्छीघ्रम् राजवेश्म प्रविश्य च कक्ष्याः सप्ताभिचक्राम महाजनसमाकुलाः। हर्म्यैर्विमानैः प्रासादैरवेक्ष्याथ समागतम् हाहाकारकृता नार्यो रामादर्शनकर्षिताः। आयतैर्विमलैर्नेत्रैरश्रुवेगपरिप्लुतैः अन्योन्यमभिवीक्षन्ते व्यक्तमार्ततरा स्त्रियः। ततो दशरथस्त्रीणाम् प्रासादेभ्यस्ततस्ततः रामशोकाभितप्तानाम् मन्दम् शुश्रावजल्पितम्। सह रामेण निर्यातो विना राममिहागतः। सूतः किम् नाम कौसल्याम् क्रोशन्तीम् प्रतिवक्ष्यति यथा च मन्ये दुर्जीवमेवम् न सुकरम् ध्रुवम्। आच्छिद्य पुत्रे निर्याते कौसल्या यत्र जीवति सत्यरूपम् तु तद्वाक्यम् राजस्त्रीणाम् निशामयन्। प्रदीप्त इव शोकेन विवेश सहसा गृहम् स प्रविश्याष्टमीम् कक्ष्याम् राजानम् दीनमातुरम्। पुत्रशोकपरिद्यूनमपश्यत् पाण्डुरे गृहे अभिगम्यतमासीनम् राजानमभिवाद्य च सुमन्त्रो रामवचनम् यथोक्तम् प्रत्यवेदयत्। स तूष्णीमेव तच्छ्रुत्वा राजा विद्रुतमानसः मूर्च्छितोऽन्यपतद्भूमौ रामशोकाभिपीडितः। ततोऽन्तः पुरमाविद्धम् मूर्च्छिते पृथिवीपतौ उच्छ्रित्य बाहू चुक्रोश नृपतौ पतिते क्षितौ। सुमित्रया तु सहिता कौसल्या पतितम् पतिम् उत्थापयामास तदा वचनम् चेदमब्रवीत्। इमम् तस्य महाभागदूतम् दुष्करकारिणः वनवासादनुप्राप्तम् कस्मान्न प्रतिभाषसे। अद्ये मम नयम् कृत्वा व्यपत्रपसि राघव उत्तिष्ठ सुकृतम् तेऽस्तु शोकेन स्यात् सहायता। देवयस्याभयाद्रामम् नानुपृच्छसि सारथिम्
नेह तिष्ठति कैकेयी विश्रब्धम् प्रतिभाष्यता सा तथोक्त्वा महाराजम् कौसल्या शोकलालसा धरण्यान्निपपाताशु बाष्पविप्लुतभाषिणी विलपन्तीम् तथा दृष्ट्वा कौसल्याम् पतिताम् भुवि पतिम् चावेक्ष्यताः सर्वाः समन्ताद्रुरुदुस्त्रियः ततस्तमन्तः पुरनादमुत्थितम् समीक्ष्य वृद्धास्तरुणाश्च मानवाः स्त्रियश्च सर्वा रुरुदुः समन्ततः पुरम् ददासीत् पुनरेव सङ्कुलम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 57 सर्गः।